मम प्रियं पुस्तकं संत रामदासस्वामिना रचितं मनाचे श्लोक एतत् पुस्तकं मम प्रियं पुस्तकं। रामदासस्वामिनः पद्यमयी एषा रचना जनानां कृते सदैव मार्गदर्शनपरा खलु। एतस्मिन् पुस्तके मनुष्यस्य मनसः कृते बहुमूल्यम् उपदेशं कृतं। गणाधीश जो ईश सर्वा गुणांचा, मुळारंभ आरंभ तो निर्गुणांचा, नमो शारदा मूळ चत्वार वाचा, गमू पंथ आनंत या राघवाचा। एतस्मिन् श्लोके ग्रंथारंभे सः गणेशवंदनां तथा सरस्वतीवंदनां करोति। तत्पश्चात् संत रामदासस्वामी जनेभ्यः सन्मार्गस्य भक्तिमार्गस्य उपदेशं करोति। मनाचे श्लोक एतस्मिन् पुस्तके स्वामिना कथितम् उपदेशम् इदानीन्तले कालेपि जनानां कृते जीवनोपयोगी अस्ति। एतस्मिन् पुस्तके 5,200 श्लोकाः सन्ति। यद्यपि लघुः एषः ग्रन्थः, तस्य कीर्तिः तु महती अस्ति। धन्यवादः।